शुभोदयं प्रसारमाध्यमस्य पाञ्चजन्यम् इति संस्कृतवार्ता कथनाय सर्वेभ्यः स्वागतं व्याहरामि। प्रवाचिका अहं नवीना अस्मि। अस्मद्देशस्य स्वातन्त्र्यसम्पादनमहायज्ञार्थम् अनेके त्यागिनः स्वप्राणान् संविधत्वेन समर्पयन्। तेलुगुभूमौ सायुधसङ्ग्रामवीरेषु अल्लूरिसीतारामराजमहाशयः अग्रगण्यः वर्तते। स्वस्य सप्तविंशतितमे वयसि एव वीरमरणं प्राप्तस्य एतस्य देशभक्तस्य पञ्चविंशत्युत्तरशततमजयन्तीं पुरस्कृत्य एवं भारतस्वातन्त्र्यस्य अमृतमहोत्सवं च पुरस्कृत्य एतस्य कांस्यप्रतिमां प्रधानमन्त्रिवर्यः नरेन्द्रमोदीमहाभागः आविष्कृतवान्। योधाग्रणी महानेता बहुमुखप्रज्ञाशाली अल्लूरिसीतारामराजः संस्कृतम् आयुर्वेदं हस्तरेखाविद्यां अश्वपालनं चैति सर्वान् अंशान् ज्ञातवान्। विशेषतया एषः वनेचराणां जनानां हृदयेषु देशभक्तिं स्वराज्य अनुरक्तिम् आङ्ग्लेयानां प्रति विद्वेषं च उत्पादयित्वा तेभ्यः वनेचरेभ्यः आयुधविनियोगे शिक्षणं दत्तवान्। आङ्ग्लेयैः कृतान् अत्याचारान् प्रतिरोद्धुं साहसिकः अल्लूरिसीतारामराजः पूर्वमेव आङ्ग्लपालकेभ्यः सन्देशं प्रेषयित्वा विविधरक्षणाकेन्द्रेषु आक्रमणानि विधाय तत्रस्थानि आयुधानि स्वसेनार्थं स्वाधीनम् अकरोत्। एवं प्रकारेण चिरकालं यावत् राक्षसानां भगवान् श्रीरामः इव आङ्ग्लेयप्रभूणां धनुर्धारी सीतारामराजः अपि भीतिकारकः अभवत्। अन्तेपि आङ्ग्लेयैः बन्दीकृतस्सन्नपि सीतारामराजः शूरत्वेनैव आत्मत्यागम् अकरोत्। एतादृशस्य महात्यागिनः स्मृत्यर्थं भारतीयपत्रालयव्यवस्था अपि पत्रालयमुद्राम् आविरकरोत्। आन्ध्रप्रदेशे एलूरुपत्तने अपि अल्लूरुसीतारामराजनाम्ना क्रीडाङ्गणम् अपि वर्तते। तेलुगुचलनचित्रक्षेत्रम् अपि मेरुसमानत्यागिनः अस्य चरित्रं दृश्यकाव्यत्वेन प्रादर्शयत्। अष्टचत्वारिंशत् वर्षेभ्यः पूर्वमेव अल्लूरुसीतारामराजु इति नामकेन तेलुगुचलनचित्रेण अस्य नायकस्य जीवितपरिचयः हृदयङ्गमतया कृतः। चलनचित्रे अस्मिन् नटशेखरेण कृष्णेन अल्लूरुसीतारामराजस्य पात्रोचितनटना अद्भुततया कृता। चलनचित्रे अस्मिन्नेव प्रत्येकतया तेलुगुवीरलेवरा अर्थात् तेलुगुवीर उत्तिष्ठ इति उत्तेजनभरितं देशभक्तिगेयम् अस्वस्थताम् अनुभवता अपि घण्टसालवर्येण पाञ्चजन्यशङ्खारावत् आदर्शप्रायरीत्या गीतं जातम्। वीररसोपेतस्य अस्य गीतस्य श्रवणमात्रेण वयमपि रोमाञ्चयुक्ताः भवेम। अस्य गेयस्य रचयितुः श्रीरङ्गं श्रीनिवासराववर्यस्य अर्थात् श्रीश्रीमहाभागस्य उत्तमगीतरचयितुः राष्ट्रियपुरस्कारः अपि प्राप्तः। चिरकालानन्तरं महानटेन NTR वर्येण अपि एकस्मिन् चलनचित्रे देशभक्तिगीतार्थम् अल्लूरुसीतारामराजस्य वेषः धृतः। इदानीन्तनकाले अपि रौद्रं रणं रुधिरम् इति चलनचित्रे अल्लूरुसीतारामराजस्य जीवितमेव आधृत्य रचयित्रा विजयेन्द्रप्रसादेन एकं पात्रं सृष्टं भवति। इत्थम् अल्लूरुसीतारामराजः न तु व्यक्तिः किन्तु महाशक्तिः मूर्तीभूतदेशभक्तिः इति वक्तुं न अतिशयोक्तिः। वन्द्याय वीराय तस्मै वन्दनानि समर्पयामि। वन्दे भारतमातरम्।